विश्वशम्भुवां विश्वं नारायणं देवं अक्षरं परमं पदं विश्वदा परमानित्यं विश्वं नारायणं हरिं विश्वमेवेद पुरुषं सर्वविश्वमुपजीवति पतिं विश्वाचास्मेश्वरम् शाश्वतं शिवमच्युतं नारायणं महादेयं विश्वात्मानं परायणं नारायणं परो ज्योतिः आत्मनारायणं परं नारायणं परो ब्रह्म तत्त्वं नारायणं परं नारायणं परो धाता ध्यानं नारायणं परं यच्च किञ्चिज्जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्चतः सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविं समुद्रेन्दं विश्वशम्भुः परमकोशा प्रतिकाशं हृदयं चाप्लवोमुखम् अथो निष्ठाधिकस्यान्ते नाभ्यामोपरि तिष्ठति युवानमालाकुलं भाति विश्वशायन्तं महः सन्तता शिलयाभिस्तु लम्बत्या कोशसन्निभं कस्यान्ते सुशिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् अस्य मध्ये महाग्निर् विश्वाचिर्विश्वतो मुखः सोऽग्रभूमे भजन् तिष्ठन्नारमजरकवि दीनभूलामदशायि रश्मय स्वस्य सन्तता सन्तापयति स्वदेहम् मापादतलमस्तकम् तस्य मध्ये महिषीका अनियो व्यवस्थितः नीलतो यदमध्यस्था विद्युलेखेव भास्वरा निवारशुकवन्तन्वि पिता भास्वतनुपमा तस्य शिकाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिव स हरि चन्द्र सोऽक्षर परम स्वरा ललाटपटले वक्षस्थलेऽस्तु मम आसादेवरमोक्तिकम् करतले श्रीमुखलेखम् कणम् सर्वाङ्गहरिचन्दनम् सुललितम् कण्ठे च मुक्तावली गोपश्रीपरेशिको विजयते गोपालचूडामणि या कुन्दे दुःसारहारधवया या शुभ्रवस्रागता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभुतिभिर्देवै सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापः निर्धाय शप्रज्ञा विद्याबुद्धि श्रियं बलम् आयुष्यं तेज आरोग्यम् निर्धाय शप्रज्ञा विद्याबुद्धि श्रियं बलम् आयुष्यं तेज आरोग्यम् देहि नेहव्यवाहनम् निर्धाय शप्रज्ञा विद्याबुद्धि श्रियं बलम् आयुष्यं तेज आरोग्यम् श्रीमेहव्यवाहनम्।